స్టార్ట్. మా చెప్పండి. తల్లి పేరు ఫస్ట్ నీ పేరు చెప్పు. నా పేరు అద్వైత్ చంద్ర. మా తల్లి గారి పేరు ప్రత్యూష. మా నాన్నగారి పేరు శరత్ చంద్ర. ఈరోజు నేను ఫస్ట్ చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ ప్రథమోऽధ్యాయः. అర్జునవిషాదయోగः. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవः మామకాः పాండవాశ్చైవ किमकुर्वत संजय. संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्. पश्यैतां पाण्डुपुत्राणामाचार्यमहतीं च व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमतः. अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युधानो विराटश्च द्रुपश्च महार्गः दुष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् कुन्तिभोजश्च जैव्यक्षतरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः. अस्माकस्तु विशिष्टाय तान् निबोधद्विजोत्तमा नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते. भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः. अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं तु धने तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्. ततः शङ्काश्च भैर्यश्च वनवाहकगोमुखाः सहसैवाभ्यहन्यन्तु सशब्दस्तु मुलोऽभवत्. ततः स्वेत्तैर्हयैर्युक्ते भवति स्यन्दने स्थितौ माधवः पाण्डवश्चैव देव्यौ शङ्खौ प्रदध्मतुः. पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महार्दः दुष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशु पृथिवीपते सौभद्रश्च महाबाहु शङ्गान् तत्पृथक् सघोषोधार्तराष्ट्राणां हृदयानुव्यधारयत नभश्च पृथिवीं चैव तुम्लोऽभ्यर्नादयन् अथ व्यवस्थिता दृष्ट्वा धार्तराष्ट्रान् कविध्वजः प्रवृत्ते शस्त्रसम्पाते धनुर्द्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमामहीपते. अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेक्षुता यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः. ज्ञानमावृत्य धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षः. एवं संजय उवाच एवं तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम्. उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति. तत्र पश्यत् स्थितान् पार्थः पितॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् सदा स्वकिरान् सुहृदश्चैव सेनयोरुभयोर्मध्योरपि तान् समीक्ष्य कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत्. अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण योत्सुमुदमुपस्थितं सीदन्ति मम गात्राणि मुखं च वर्धुष्यति वेपथ्युश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसदे हस्तात् त्वच्चैव परिदह्यते
यत् शक्नोम्यवस्तातुं प्रमदीव च मे मनः निमित्तान् च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नो राज्यं भोगादुकानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः स्वजुलाः पौत्राः स्याः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मयि कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रये यस्मान् हत्वैतानाततायन तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् बान्धवान् स्वजनं गतिं हत्वा सुखी अस्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसा कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन अहो उल्लक्षये कुलक्षय प्रणश्यन्ति कुलधर्मान् सनातनः धर्मे नष्टे फलं कृत्स्नम् अधर्मोऽभिवत्युत अधर्माभ्यवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाषु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो शेषां लुप्तपिण्डोदकक्रियाः दोषे रेतैर्कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्मशाश्वताः उत्साहनकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुम अहो पतमः पापं कर्तुं व्यवस्थिता वयं कुलक्षयकृतं कर्तुं व्यवस्थिता यद्राज्य वयं यत्राज्यसुतलोभेन हन्तुं स्वजनमुद्यत यदि मामप्रतीकारम् अशास्त्रं शस्त्रपाणय धार्तराष्ट्रारणे हन्युः तन्मे क्षेमकरं भवेत् संजय उवाच एवं उक्त्वा अर्जुनस्तङ्गे रतोपस्थ उभाविशत् विसृज्य शरं चापं शोकसंविघ्नमानसः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः అద్వైత్ చాలా బాగా చెప్పావు. ఒక్క ఎలాగంటే ఫస్ట్ పాదము ఎండింగ్ చేసేటప్పుడు దీర్ఘాలున్న కాడప్టే రావట్లే. ఇప్పుడు చూడు, ఉత్సన్నకుల ధర్మాణం అలా తీసుకోవాలా. ఏవ ముక్త్వార్జున సంఖ్యే దీర్ఘాలున్నాయి, సంఖ్యే కట్ చేస్తున్నావు. అది కొంచెము ప్రాక్టీస్ చేస్తే అయిపోయి. చాలా బాగా చెప్తున్నావు. ఎక్కడ మెమరీ గాని ఎక్సలెంట్, వెరీ గుడ్. జై గురుదత్త.